ஸ்ரீமத் பாகவத மகாபுராணம் 3வது அத்தியாயம் 1வது ஸ்கந்தம். ஸ்ரீ பகவானது திரு அவதாரங்களை கூறுதல். சூத உவாச்ச ஜக்ருஹே பௌருஷம் ரூபம் பகவான் மகதாதிபிஹி சம்பூதம் ஷோடசகலாம் ஆதௌ லோகசிஸ்ருக்ஷயா யஸ்யாம் பசி ஷயானஸ்ய योगनिद्रां वितन्वतः नाभिह्रदाम्बुजातासीत् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम् पश्यन्त्यधो रूपमदप्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतं सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यम्भरकुण्डलोल्लसत् एतन्नानावताराणां निधानं बीजमव्ययम् यस्मां शांसेन सृज्यन्ते देवतिर्यङ्नराधयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायास्य रसातलगतां मही उद्धरिष्यन्नुपाधत्त यज्ञेश सौखरं वपुः तृतीयमृषिसर्गं च देवर्षित्वमुपेत्य सः तन्त्रं सात्वतमाचष्ट नैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकलासर्गे नरनारायणावृषि भूद्वात्मोपशमोपेतम् अकरोद्दुश्चरं तपः पञ्चमकपिलो नाम सिद्धेशकालविप्लुतं प्रोवाचासुरये साङ्ख्यं तद्वग्रामविनिर्णयं षष्ठे अत्रेरपत्यत्वं वृतप्राप्तो न सूयया आन्वीक्षिकीमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकूत्यं रुचेर्यज्ञोऽभ्यजायत स यामाद्यै सुरगणैरपात्स्वाम्भुव भुवान्तरम् अष्टमे मेरुदेव्यां तु नाभेर्जात उरुक्रमः दर्शयन् वर्त्मधीराणां सर्वाश्रमनमस्कृतं ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुक्ते मामोषधीर्विप्रास्तेनायं स उषत्तमः रूपं स जगृहे मात्स्यं चाक्षुषोधधि संप्लवे नाव्यारोप्य महीमय्याम् आपाद्वैवस्वतं मनुं सुरासुराणां मुदिदं मत्नतां मन्तराचलं तद्ध्रे कमठरूपेण पृष्ठ एकादशे विपुः दान्वन्तरं द्वादशमं त्रयोदशममेव च अपाययत् सुरानन्यान् मोहिन्या मोहयन् स्त्रियाः चतुर्दशं नारसिंहं बिभ्रत् दैत्येन्द्रमूर्जितं दधार करजैर्वक्षस्येरकां कटकृद्यथा पञ्चदशं वामनकं कृत्वा घादध्वरं भलेः पदत्रयं याचमानः
प्रत्यादित्सुस्त्रिविष्ठपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृत्व कुपितो निक्षत्रामकरोन्महीं तत सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरो शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहाधीनि चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिमे वृष्णीषु प्राप्य जन्मनि रामकृष्णाविधिभुवो भगवानहरत्परम् ततः खलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धो नाम्ना जनसुतः किक्कटेषु भविष्यति अथासौ युगसन्ध्यायां तस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतिः अवतारा ह्यसङ्ख्येया हरे सत्त्वनिधे द्विजाः यथा विधासि न खुल्या सरसस्युसहस्रशः ऋषयो मनवो देवा मनुपुत्रा महौजसः खला सर्वे हरेरेव स प्रजापतयस्तथा एतेषां सकला पुंस कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे जन्मगुह्यं भगवतो य एतत्प्रयतो नरः सायं प्रातर्गृह्णन् भक्त्या दुःखग्रामाद्विमुच्यते एतद्रूपं भगवतो ह्यरूपस्य चिदात्मनः मायागुणैर्विरचितं महदादिभिरात्मनि यथा नभसि मेघौघो रेणुर्वा पार्थिवो नीले एवं द्रष्टरि दृश्यत्वाम् आरोपितम् अबुद्धिभिः अथ परं यदव्यक्तम् अव्यूढगुणव्यूहितम् अदृष्टाश्रितवस्तुत्वात् स जीवो यत्पुनर्भवः यत्रेमे सदसद्रूपे प्रतिषिद्धे स्वसंविधा अविद्ययात्मनि कृते इति तद्ब्रह्मदर्शनम् यत्येषो परता देवी माया वैशारधीमतिः सम्पन्न ये वेति विदुर्महिम्नि स्वे महीयते एवं जन्मानि कर्माणि ह्यकर्तुर्राजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदं विश्वं ममोघलीलः सृजत्यवत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिघं जिघ्रति षड्गुणेशः न चास्य कच्चिन्निपुणेन धातुर् अवैति जन्तुकुमनीश ऊदीः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नडचर्यामि वाज्ञः स वेदधातु पदवीं परस्य दुरन्तवीर्यस्य रताङ्गपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अतेह धन्या भगवन्त इत्थं
यद्वासुदेवे अखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्त उग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः निःश्रेयवसाय लोकस्य धन्यं स्वस्त्ययनं महत् तदिदं ग्राहयामास सुतमात्मवतां वरं सर्ववेदेतिहासानां सारं सारं समुद्धृतं स तु संस्रावयामास महाराजं परीक्षितं प्रायोपविष्टं गङ्गायां परीतं परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानाधिभिः सह कलौ नष्टदृशामेष पुराणार्कोऽधुनोदितः तत्र कीर्तयतो विप्रर्षेर्भूरि तेजसः अहं चाद्यगमं तत्र निविष्टस्तदनुग्रहात् सोऽहं श्रावयिष्यामि यथाधीतं यथामति. ஸ்ரீமத் பாகவத மகாபுராணம் முதலாவது ஸ்கந்தத்தில் 3வது அத்தியாயம் முற்றிற்று. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்த நாராயண அகில குரு பகவன் நமஸ்தே.